श्रीमन्महागणाधिपतये नमः श्रीशाम वसदाशिवाय नमः हरिः ॐ गणानान्त्वा गणपादिग्गो हवामहे प्रियाणान्त्वा प्रियापादिग्गो हवामहे निधीनान्त्वा निधिपादिग्गो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप् जागत्या निष्टुप् पङ्क्त्या सह बृहत्स्नेहा काकुत्सूचिभिः सम्यन्तु तदा विपदाजाश्च दुःखपदास्त्रिपदाजाश्च खड्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः सम्यन्तु तदा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्त दैव्याः पूर्वेकाम् पन्था मनुदस्य धीरा पन्वालिभिरेतयो नरसिन्न जज्जाग्रतो दूरमुदैति दैवन्ततु सुप्तस्य तथैवैति दूरङ्गमम् ज्योतिकाञ्ज्योतिरेकम् तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जह्ने गृह्णन्ति विदधे कुदीराः जद पूर्वम् यक्षमन्दः प्रजानान् तन्मे मनः शिव सङ्कल्पमस्तु जग्रज्ञानमुदचेतो भेदिश्च ज्योतिरन्तरमृतम् प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव सङ्कल्पमस्तु येनेदम् भूतम् भुवनम् भविष्यत्परिगृहीतमृते न सर्वम् येन यज्ञस्तायते सप्तभूता तन्मे मनः शिव सङ्कल्पमस्तु यस्मिन्द्रिजः सामजजोगुङ्गे तस्मिन् प्रतिष्ठिता रचनाभाविवाराः यस्मिंश्चित्तघ्नो सर्वमोदम् प्रजानान् तन्मे मनः शिव सङ्कल्पमस्तु सुकारतिरश्वानिव जन्मनुख्यान्निर्णीयते भीषो दुर्वाजिनदिव रप्रतिष्ठन् जलजिरञ्जविष्ठन् तन्मे मनः शिव सङ्कल्पमस्तु हरिः ॐ सहस्रशीरिका पुरुषः सहस्राक्षः सहस्रपाद स भूमिपुं सर्वतस्मिद्वाद्यतिष्ठद्दशाङ्गुलम् पुरुष ेदघ्नम् सर्वम् यद्भूतम् यच्च भाव्यम् भूतामृतपस्येषानो जदन्येनातिरोहति एतावानस्य महिमा तोजायांश्च पूरुकः पादोऽस्य विषमा भूतानि त्रिपादस्यामृतम् दिवे त्रिपादुर्वदयपुरुकः पादोऽसेहा भवत्पुनः ततो विघ्वम् व्यक्रामत्साशनानशने अभि ततो विराडजायदभिराजो अधिपूरुकः जातो अत्यरिक्षत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूताः सम्भृतम् विकलाद्यम् पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतरिथः सामानि जज्ञे छन्दाग्मुषे जज्ञे तस्माद्यजुस्तस्माद् जायत तस्मादशवा अजायन्त जेगेजो भयादतः गावो भजद्भिरे तस्माद्तस्माज्जाता अजावयः रञ्जज्ञम् बलिक्षन् पुरुषम् जातमग्रतः तेन देवा अयजम् दसाध्यारिकयश्च जे यत्पुरुखम् व्यदधुः प्रतिधा व्यकल्पयन् मुखम् किमस्यासि किम् बाहू किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासि बाहू गायन्यः कृतः ऊरुतस्य जनवैश्यः अनुव्याघ्नशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुख गभिरजायत नाभ्या आसीदन्तरिक्षकु शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रा तथा लोकाम् अकृपयन् यत्पुरुषेण हविता देव यज्ञमतन्वत वसन्तोऽस्यासीदाज्यम् ग्रीकमिदमः शरद्रविः सप्ताशासन् परिदयस्त्रीः सप्त समिहः कृताः देवा यद्यज्ञम् तन्वान अभद्नन् पुरुखम् पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्म
ब्रह्मान्यासन्न देहनागम् महिमानः सचन्द्रचतुरपूर्वे साध्याः सन्ति देवाः अद्भ्यः संहृताः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तनागे तस्य त्वष्टाभिदधूपमेति तन्मर्तस्य देवत्वमायानामगरे वेदाहमेतम् बुरुकम् महान्तमादित्यवर्णन्तमसः परस्तात् तमे अभ्येदितवादि मृत्युमेति नान्यः पन्थाभिद्यते यनाय प्रजापतिश्चरति गृहे अन्तरजायमानो बहुरामि जायते तस्य योनिम् परिपश्यन्ति धीरास्तस्मिन् नातस्त्रभुवनानि विश्वा यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचम् ब्राह्मण् जनयन्तो देवा अग्रे तदब्रुवन् यस्मैवम् ब्राह्मणो विद्या तस्य देवा असन्वसे श्रेष्ठते लक्ष्मीष्टपत्न्या बहूना देवासे नक्षत्राणि रूपमश्विनौ व्यात्तम् इषन्निधानामुम् महिधान सर्वलोकम् महिधान हरिः ओम् आशुशिशानो ऋकभून देवो घनाघनः शोभणश्च ऋकणीनाम् सङ्ग्रन्दनो निमिख एकवीरः शतपुंसेना अजयत्सागमिन्द्रः सङ्ग्रन्दनेना निमिखेन विष्णुना दुःखारेण दुश्चवनेन विष्णुना तदिन्द्रेण जयत तत्सहद्वञ्जुतो नर इभुहस्तेन वृषणा स इभुहस्तैः सनिखङ्गेर्वशी सग्रस्रष्टा सयुध इन्द्रो गणेन सोमपाहुशर्गुरथन्माग्रभिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामितराम् अपवादमानः प्रभञ्जन्सेनाः प्रवृणोञ्जुधा जयन्नस्माकमेद्यविता रथानाम् फलविज्ञायश्च वीरः ब्रवीरः सोऽस्मान् पाजे सहमान उग्रः अभिवीरो अभिसद्वासहो जायैत्रमिन्द्ररथमातिष्ठ गोविद गोत्रविदम् गोविदम् वज्रबाहुञ्जयन्त वज्रवेणम् तमोजसा इमगो स जाता अनुवीरयध्वमिन्द्रपुंसकायो अनुसपुंरभम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्टवनः प्रेतना काडयुभ्यो मातपुंसेना अवतु प्रयुत्सु इन्द्र आसान्येता बृहस्पतिर्दक्षिणा जन्यः पुर एतु सोमः देवसेना नाम विभञ्जनीनाञ्जयन्तीना मरुतो जन्त्वग्रह्म इन्द्रस्य कृष्णो वरुणस्य राज्ञ आदिव्यानाम् मरुताग्सर्ग उग्रह्म महामनसाम् भुवनश्च वानाम् गोपो देवानाञ्जय दामुदस्थात् उद्धरिभयमदयन्नायुधान्युत्सत्वनामामदानाम् मनाघुंसि उद्वैतहन्वाजिनाम् वाजिनान्युदरथानाम् जयताञ्जन्तुघोघाः अस्माकमिन्द्रः समृते कुर्वजे अस्माकञ्जा एकवस्थायन्तु अस्माकम् वीरा उत्तमे भवन्तस्मादेवा अवदाहवेहो अमेकाञ्चित्तम् प्रतिरो भयन्ति गृहाणाङ्गान्यव्ये परेः अभिप्रेहि निर्दहरित्सुशोकैरन्ध्रेणामित्रास्तमसा सचन्दाम् अवशिष्टावरापद शर्वे ब्रह्म सघोषिते गच्छामि पुरान् प्रपद्य स्वमामेकाम् कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सन्मजच्छतु उग्रावः सन्दुराहवो न निर्याजथा सत असौजासेना मरुतः परे आमभ्यैति न ओजसा स्मृतमाना ताङ्गूहत तमसा पव्रतेन जतामि अन्यो अन्यन्न जानन्न जत्रमाणाः सम्पतन्ति कुमाराभिषिता इव तन्न इन्द्रो बृहस्पतिरदितिः सन्मजच्छतु विश्वाः सन्मजच्छतु मर्माणि ते ब्रह्मणा चालयामि सोमस्वा राजामि तेनानुमस्ताम् गुरोर्वयो करुणस्ते कृणोतु जयन्तन्वानुदेवा वदन्तु हरिः ओम् विभ्राड् बृहद्विवधु सौम्यम् मध्वा युद्ध
तद्यज्ञापदावभिहूतम् पादजूतोजो अभिरक्षादित्मना प्रजाः उपोखपुरुधाभिराजति उदत्यम् जातवेदसम् देवम् वहन्ति केतवः देशे पिशवाय सूर्यम् जेनापावकचक्षसा पुरण्यन्तम् जनाम् अनु त्वम् वरुण पश्यसि दैत्यावध्वजो आगतम् रथेन सूर्यत्वचा मध्वाजन्यम् सर्वम् जाते तम् प्रग्नथायम् वेदश्चितरम् देवानाम् तम् प्रग्नथा पूर्वथा विश्वथे मथा चेष्टदातिम् वैः कथक् सविदम् प्रवीचीनम् विजनन्दोहसि दुनिमाशुञ्जयन्तमनुयासुवर्धसे अयम् वेदश्चोदय प्रश्नीकृता ज्योतिर्जरायोरजसोऽभिमाने इममपाग्मसङ्गमे सूर्यस्य शिशुन्नपि परमतिभिहन्ति चितलम् देवानामुदगादमेकञ्चक्षुरमित्रस्य वारुणस्याग्नेः आप्राद्यावापि जीवे अन्तरिक्षग् सूरज आत्मा जगतस्तस्तु कष्ट आनपिराभिर्दिरथे सुषस्तिपिशवानरः सविता देव एतु अपि रथा युवानो मत्सदानो पिशवम् जगदभिपितुले मनीखा जगद्यपच्चपितरहन्नुदगा अभिसूर्य सर्वम् तदिन्द्रदे वशे कारणे विश्वादरिशदोचोऽभिहृदसि सूर्य विश्वमादासि रोचनम् तत्सूर्यस्य देवत्वम् तन्महित्वम् मयाकृतोऽर्पितदग् सञ्जहारो जदेदयुक्त हरितः सदस्तादाद्रात्रिपासस्तनुते शिवस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपम् कृणुते चौरूपस्ते अनन्तमन्यनुषदस्य पायः कृष्णमन्यद्धरितः सम्भरन्ति मन्महासि सूर्यवडादित्यमहासि महस्ते सतो महिमावरस्य तीर्थ देवमहासि वत्सूर्यश्रवसामहासि देवमहासि मह्ना देवानामसिद्धः पुरोहितोऽभ्योतिरदाभ्यम् सायन्त इव सूर्यम् विश्वे इन्द्रस्य वक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदेति अद्या देवा उदितः सूर्यस्य निरग्म् हसः विवृतानिरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदिभिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा प्रतमानो निवेशयन्नमिदम् पर्यन्त हिरण्ययेन सवितारथेन देवो जातिभुवनानि पश्यन्न हरिः ॐ ॐ भू ॐ वा ॐ सा ॐ नमस्ते रुद्रमन्यव उतो द इखवे नमः आहुभ्यामुदते नमः जाते रुद्रशिवातनुरघोरा कामकाशिनी तयास्तन्वासन्तमया गिरिशन्ता विचाकशीः जामि कुङ्गिरिशन्त हस्ते विहर्षस्तवे शिवाङ्गिरिदता गुरुमाहि पुंसेः पुरुकम् जगत् शिवेन प्रसादवा गिरिशा चापदामसि यथा नः सर्वमिच्छगदयक्ष्मग् सुभना असर अध्रवोचरधि वक्ता प्रथमो दैव्योऽभिखग अहिंश्च सर्वाञ्जम् भयम् सर्वाश्च जातु धान्यो धराजीः परासुव असौ यस्ताम्रो अरुण उदवभ्रुः सुमङ्गलः जे चैनगोर्गदा अभितो दिक्षु श्रिताः सहस्रशो वैहाग्मुहेडवीमये असौ जो वा सर्वति नीरग्रीवो विरोहितः उतैनम् गोपा अग्रिसन्नदिसन्नुदहार्जः सृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अधोजे अस्य सर्वानो हन्तेभ्यो परम् नमः प्रवञ्चधन्वनस्त्वमुभयोरान्योजाम जाश्वते हस्त इव वा परादा भगवो गव विद्यम् धनुः गमनभिनोऽभिशल्यो बाणवाहुत अनेशन्नस्य जा इव आभूतस्य निखम् गतिः जाते हेतिम् मेढुष्टमहस्ते बभूवते धनुः तया स्मा विश्व
स्वतस्त्वमायक्ष्मयामरिभुज परितीर्थन्वनो हेतिरस्मान्द्रेणक्तु विश्वतः अथो जपि भूतिस्तवारे असमन्निधेहितम् भवतप्यधनुष्भग्नो सहसराक्षसते भूते निशीर्जशल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायानाथताय कृष्णवे उभाभ्याम् ततेरवो बाहुभ्याम् तव धन्वने मानो महान्तमुत मानो अर्भकम् मान उक्षन्तमुत मान उक्षितम् मानोपधीः पितरम् मुत मातरम् मानः क्रियास्तन्वो रुद्ररीरिखः मानस्तो केतन ये मान आयुधि मानो गोभुमानो अश्वे कुरीरिखः मानो वीरान्द्रभामिनो पधीरिह विकमन्तः सदवितवाहवामहे नमो हिरण्यबाहवे सेनान्निर्दिशाम् च पतये नमो नमो भिक्षेभ्यो हरिकेशेभ्यः वसूनाम् पतये नमो नमः शक्तिञ्जराय धीमहि पथीनाम् पतये नमो नमो हरिकेशायोपवेदिने पुष्टानाम् पतये नमो नमो कब्लुषाय व्याधिने नानाम् पतये नमो नमो भवस्य हेत्यै जगदाम् पतये नमो नमो रुदधाय कथायिने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्यै वनानाम् पतये नमो नमो रोहितायस्त पतये वृक्षाणाम् पतये नमो नमो भुवन्तये पारिवस्त्रतायौघदीनाम् पतये नमो नमो मन्त्रिणे पाणिजाय कक्षाणाम् पतये नमो नम उच्चैर्घोकाय क्रन्दय ते पतीनाम् पतये नमो नमः कृष्णाय दया सत्त्वनाम् पतये नमो नमः सहमानाय निव्याधिर आव्याधिनीनाम् पतये नमो नमो निखण्डिने कपुभायस्तेनाम् पतये नमो नमो निचेलवे परिचरायारण्यानाम् पतये नमो नमो पञ्चदे परिपञ्चदे स्थायूनाम् पतये नमो नमो निखण्डिन इभुधिमते तस्कराणाम् पतये नमो नमः श्रीकायिभ्यो जिगाग्मो ष्णताम् पतये नमो नमो श्रीमद्भ्यो न कञ्चद्भ्यो विवृन्दानाम् पतये नमः नम श्रीकिणे गिरिचराय गुरुञ्चानाम् पतये नमो नम इभुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आधन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विषेदभ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयाने आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्रीभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्ति लक्ष्यश्च वो नमो नम उगणाभ्यश्च गणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो भिरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतेभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः गुरारेभ्यः कन्मारेभ्यश्च वो नमो नमो निवारेभ्यः मुञ्जिष्ठेभ्यश्च वो नमो नमः स्वरिभ्यो मृगायुभ्यश्च वो नमो नमः सभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च वराय च नमः शर्पाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः त्वप्रदिने च वित्तकेशाय च नमः सहस्राक्षाय च शतघन्वने च नमो गिरिशयाय च शिविष्टाय च नमो मे दुष्टमाय जेगुमते च नमो रसवाय च ब्राह्मणाय च नमो बृहते च परिधीयसे च नमो कृताय च सविधे च नमो व्याय च प्रथमाय च नम आशवे च धिराय च नमः शीघ्राय च शीघ्राय च नम ऊर्म
कौन्याय च वसुकन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगलाय च नमो जघन्याय च पुण्याय च नमः शोभ्याय च प्रतिसजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उपजाय च कल्याय च कन्याय च कक्षाय च नमः शवाय च प्रतिशवाय च नमः सुखेणाय च सुरथाय च नमः शूराय च वभिने च नमो विल्मिने च कवचिने च नमो बर्मिणे च परूदिने च नमः सुधाय च सुरसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो कृष्णवे च प्रवेशाय च नमो निखण्डिने च कुधिमदे च नमस्ति क्षेकवे चायुधिने च नमः आयुधाय च सुधन्वने च नमः सुध्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैषन्दाय च नमः कुप्याय च वट्याय च नमो दिव्याय च तव्याय च नमो मेघ्याय च विद्युत्याय च नमो पर्याय च नमो वात्याय च ऋग्व्याय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च य च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो देवताय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रथर य चोत्तरणाय च नमस्तीर्घाय च कूल्याय च नमः शक्याय च वेन्याय च नमः श्रीकट्याय च प्रभाजाय च नमः तिपुंशिराय च क्षयणाय च नमः कपर्दिने च पुरस्तये च नमः हिरण्याय च प्रपथ्याय च नमो कृत्याय च गोष्ठ्याय च नमस्तल्याय च गेशाय च नमो निरुद्राय च निवेद्याय च नमः काट्याय च गर्भरेष्ठाय च नमः सुख्याय च हरिप्याय च नमः पापुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः कर्णाय च वर्णसदाय च नमः गुरमाणाय च विरते च नमः आखिदते च प्रकिदते च नमः इगुभिर्भ्यो धनुकृभिश्च वो नमो नमो महागिरिभ्यो देवानाग्निहृदयेभ्यो नमोऽभिजिन्वतेभ्यो नमोऽभिक्षीणतेभ्यो नमः निरहदेभ्यः द्रावे अन्धस्वते दरिद्रनीलोहित आसाम्रजानामेकां पशूनां मेर्मारोमोचनः किञ्चनां मनो इमारुदराय तवसेकमर्दिने च यद्वीराय कृतवरा महेमतीः तथा शमसद्विपदे चतुपदे विश्वं पुष्टं ग्रामे अस्मिन्ननादुरं जागेर्द्रशिवातनुः शिवा विश्वाभेकजि शिवारुदस्य भेकजि तयानो मृणजीवसे परिणो रुद्रस्य हेतुर्भेणत्वकस्य जन्मतिरगायोः अवस्थिरामगवद्यस्तानुभवेष्कोगाय तनयाय मृड मीदुष्टमशिवतमशिवो नः सुमना भव परमेर्वृक्ष आयुतन्निधाय वृत्तिम्बसान आचरभिनाकम् विभ्रदागहि विकीर्द्रभिरोहित नमस्ते अस्तु भगवः चास्ते सहस्रगुंहेतयोन्यमस्मन्निवन्तु ताः सहस्राणि सहस्रशो भोस्तव हेतयः तासामीशानो भगवः पराजीनामुखाकृति असङ्ख्याता सहस्राणि देवदा अधिभूम्याम् एकाकु सहस्रयोजने पदन्वामि तन्मसि अस्मिन्महत्यर्णवेन्दरिक्षे भवादि एकाकु सहस्रयोजने पदन्वानि तन्मसि नीलग्रीवाशिति कण्ठादिवगूर्धा उपश्रिताः एकाकु सहस्रयोजने पदन्वानि तन्मसि नीलग्रीवाशिति कण्ठाः सपाधः समाचराः एका
सहस्रयो जनेव गण्वादि तन्मासि जे वृक्षे कुशपिण्डदानीलग्रीवाभिरोहिताः एकाग्रसहस्रयो जनेव गण्वादि तन्मासि जे भूतानामधिपतयोऽभिशिखासः कमर्दिनः एकाग्रसहस्रयो जनेव गण्वादि तन्मासि जे पथाम्बतिरक्षय ऐलविदायुजुधः एकाग्रसहस्रयो जनेव धन्वानि तन्वसि जे तीर्थानि प्रचरन्ति निकास्तानि कम्बिनः एकाग्रसहस्रयोजनेव धन्वानि तन्वसि जेने कुविद्धन्ति पात्रे कुपिबतो जनान् एकाग्रसहस्रयोजनेव धन्वानि तन्वसि जपेतावन्तश्च भूयाग्मसश्च दिशो द्राविदस्थिरे एकाग्रसहस्रयोजनेव धन्वानि तन्वसि नमो दुर्दलेभ्यो जे दिविलेखाम्बरिकमिकवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशो दीचीर्दशोर्वाः तेभ्यो नमो अस्तु ते नो बन्तु ते नो मृडयन्तु ते जन्विकमोजश्च नो द्वेष्टितमेकाञ्जम् वेद नमः नमो सूर्येभ्यो जेन्तरिक्षे जेताम्बादमिकवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशो दीचीर्दशोर्वाः तेभ्यो नमो अस्तु ते नो बन्तु ते नो मृडयन्तु ते जन्विकमोजश्च नो द्वेष्टितमेकाञ्जम् वेद नमः नमो सूर्येभ्यो जे पृथिव्यान्देव मन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशो दीचीर्दशोर्वाः तेभ्यो नमो अस्तु ते नो बन्तु ते नो मृडयन्तु ते जन्विकमोजश्च नो द्वेष्टितमेकाञ्जम् वेद नमः ॐ सा ॐ वा ॐ हरि ॐ ्रातेतावानस्तनुभो विव्रताः प्रजावन्तः स चेमहि एकतेरुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैकतेरुद्रभाग आकुस्ते पशुः अवरुद्रमधीमैषवदेवन्त्र्यम्बकम् जथानोऽभ्यस्य संस्कारभ्यथानः शेयसंस्कारभ्यथानोऽव्यवसायातो एकजमसि भेकजम् गवेश्म य पुरुखाय भेकजम् सुखम् मेखाय मेख्यै त्र्यम्बकम् जजामहे सुगन्धिम् पुष्टिवर्धनम् कृपालुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकम् जजामहे सुगन्धिम् पतिवेदनम् कृपालुकमिव बन्धनादितो मुक्षीयमामुदः एतत्ते रुद्रावसन्तेन परो मूजवतो धीः अवदत धन्वापि नाकावसः कृत्तिवासा अहिपुंसन्नः शिवो धीः त्यायुखम् च मदग्नेः कश्यपस्य त्यायुखम् जदेवे खुद्रायुखम् तन्नो अस्तु त्यायुखम् शिवो नामाशिवधीतिस्ते पिता नमस्ते अस्तु मामाहिपुंसीः निवर्तयाम्यायुखे नाद्याय प्रजननाय समोघाय सुप्रजास्वाय सुदीर्घाय हरिः ॐ कृष्ट भीमश्च ध्वान्तश्च धूरिश्च सा सम्भांश्चाभियुगाशभिक्षिपः स्वाहा अग्निगोहृदयेनाशनिगो हृदयाग्रेण पशुपतिम् कृष्णहृदयेन भवञ्जघना सर्वम् कृष्णाभ्यामीशानमन्मन्युना महादेवमन्तः परिशम्य देवम् वरिष्ठुनापशिष्टहनुः शिङ्गीकोशाभ्याम् उग्रल्लोहितेन मित्रकु सौव्रतेन रुद्रन्दौ प्रत्येनेन्द्रम् प्रक्रीडेन मरुतो बलेन साध्यान्तमुदा भवस्य कण्ठ्यकु रुद्रस्यान्तः पार्श्वम् महादेवस्य च सर्वस्य वरिष्ठुः पशुपतेः पुरीत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा माग्मुसेभ्यः स्वाहा माग्मुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा
आयासाय सवाह प्रायासाय सवाह संजासाय सवाह व्यासाय सवाहोद्यासाय सवाह शुचे सवाह शोचते सवाह शोचमानाय सवाह शोकाय सवाह त्वपसे सवाह तप्यते सवाह तप्यमानाय सवाह तप्ताय सवाह घन्माय सवाह निकृत्यै सवाह प्रायश्चित्यै सवाह देहजाय सवाह जमाय सवाह अन्धकाय सवाह मृत्यवे सवाह ब्रह्मणे सवाह ब्रह्महत्यायै सवाह विषवेभ्यो देवेभ्यः स्वाहाद्याव हरि ओम नाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे चन्द्रेण कल्पन्ताम् प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे चन्द्रेण कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शम च मे पद्म च मे गानि च मे स्थीनि च मे परुङ्कि च मे शरीराणि च म आयुश्च मे जरा च मे जन्मेन कल्पन्ताम् जैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे परिमा च मे रथिमा च मे परिधिमा च मे द्राधिमा च मे वृद्धं च मे वृद्धिश्च मे जन्मेन कल्पन्ताम् सत्यं च मे सन्धा च मे जगच्च मे धनञ्च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्यमानं च मे सूक्तं च मे सुकृतं च मे चन्द्रेण कल्पन्ताम् मृतं च मे मृतं च मे यक्ष्मं च मे नामल च मे जीवातुश्च मे दीर्घायुतं च मे नमितं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे चन्द्रेण कल्पन्ताम् जन्ता च मे हृदा च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञातं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे चन्द्रेण कल्पन्ताम् शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे प्रसीयश्च मे दशश्च मे चन्द्रेण कल्पन्ताम् कूर्च मे सुनृता च मे पयश्च मे रसश्च मे कृतं च मे मधु च मे सन्धिश्च मे सभीतिश्च मे कृतिश्च मे वृष्टिश्च मे चैकं च म औद्भिद्यं च मे चन्द्रेण कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे पिभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे भूयवं च मे चिदं च मे नं च मे क्षु च मे चन्द्रेण कल्पन्ताम् वित्तं च मे प्रेत्यं च मे भूतं च मे भवितं च मे सुखं च मे सुपथ्यं च मर्थं च मर्तिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे चन्द्रेण कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मृगाश्च मे खल्वाश्च मे प्रियं गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे चन्द्रेण कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरायश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे चन्द्रेण कल्पन्ताम् अग्निश्च म आपश्च मे वीरुधश्च म ओघनयश्च मे कृष्णपचाश्च मे कृष्णपचाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे चन्द्रेण कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे तश्च म एमश्च म इत्याश्च मे गतिश्च मे चन्द्रेण कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे कूका च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे चन्द्रेण कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे चन्द्रेण कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे चन्द्रेण कल्पन्ताम् अग्निश्च मे रश्मिश्च मे नाभ्यश्च मे दिवतिश्च म उपाग्निश्च मेन्द्रयामश्च म ऐन्द्रवायवश्च मे वैदा वरुणश्च म आश्विश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मन्थी च मे चन्द्रेण कल्पन्ताम् आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्रश्च मे महावैश्वदेवश्च मे मर्वतीयाश्च मे केवल्यश्च मे सावितश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे चन्द्रेण कल्पन्ताम् शुचश्च मे चमसा च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रामाणश्च मे दिववणे च मे भूतवृक्ष म आधवनीयश्च मे वेदिश्च मे परि
हरिष्ठमे वरिष्ठमे स्वगाकारिष्ठमे जनेन कल्पन्तम् अग्निष्ठमे ब्रह्मष्ठमे कष्ठमे सूर्यष्ठमे तारष्ठमे स्वमेधष्ठमे पृथिवीष्ठमे दिदिष्ठमे दिदिष्ठमे यौष्टमेऽङ्गुलयः शकबलयो दिशष्ठमे जनेन कल्पन्तम् वेदञ्चमे नितमष्टमे तपष्टमे संवत्सरष्टमे होरात्रे पूर्वस्मीवे बृहदरकन्तरे चमे जनेन कल्पन्तम् एकाचमे तिसष्टमे तिसष्टमे पञ्चचमे पञ्चचमे सप्तचमे सप्तचमे नवचमे नवचम एकादश चम एकादश चमे त्रयोदश चमे त्रयोदश चमे पञ्चदश चमे पञ्चदश चमे सप्तदश चमे सप्तदश चमे नवदश चमे नवदश चम एकविंशतिष्ठम एकविंशतिष्ठमे त्रयोविंशतिष्ठमे त्रयोविंशतिष्ठमे पञ्चविंशतिष्ठमे पञ्चविंशतिष्ठमे सप्तविंशतिष्ठमे सप्तविंशतिष्ठमे नवविंशतिष्ठमे नवविंशतिष्ठम एकविंशतिष्ठम एकविंशतिष्ठमे त्रयस्विंशतिष्ठमे जनेन कल्पन्तम् चतुरष्टमेष्टौ चमेष्टौ चमे द्वादश चमे द्वादश चमे षोडश चमे षोडश चमे विघुंशतिष्ठमे विघुंशतिष्ठमे चतुर्विघुंशतिष्ठमे चतुर्विघुंशतिष्ठमे अष्टाविघुंशतिष्ठमे अष्टाविघुंशतिष्ठमे द्वात्रिघुंशतिष्ठमे द्वात्रिघुंशतिष्ठमे षट्त्रिघुंशतिष्ठमे षट्त्रिघुंशतिष्ठमे चत्वारिघुंशतिष्ठमे चत्वारिघुंशतिष्ठमे चतुश्चत्वारिघुंशतिष्ठमे चतुश्चत्वारिघुंशतिष्ठमे अष्टाचत्वारिघुंशतिष्ठमे जनेन कल्पन्तम् त्यविष्टमे त्यविचमे द्वित्यवाच्यमे द्वितीयौहि चमे पञ्चाविष्टमे पञ्चाविचमे त्रिवचष्टमे त्रिवचाचमे तृजवाच्यमे तृजोहि चमे जनेन कल्पन्तम् अष्टवाच्यमे अष्टौहि चम उच्चाचमे वशाचम एकादशमे देहष्टमे अर्वांश्चमे देहष्टमे जनेन कल्पन्तम् पाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा प्रसवे स्वाहा प्रसवे स्वाहा स्वाहा मे मुदाय स्वाहा मुदाय वैनघूषिणाय स्वाहा विनघूषिणान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राण्यत्राय जन्दासि चमन ऊर्जेत्वा पृष्ठेत्वा प्रजानां त्वाधिपत्याय आयोजनेन कल्पतां प्राणोजनेन कल्पतां चक्षुर्जन्ये न कल्पताग् श्रोत्रं जन्ये न कल्पतां वाग्यन्ये न कल्पतां मनोजन्ये न कल्पतां आत्मा जन्ये न कल्पतां ब्रह्माजन्ये न कल्पतां ज्योतिर्जन्ये न कल्पताग् स्वजन्ये न कल्पतां पृष्ठं जन्ये न कल्पतां जन्यो जन्ये न कल्पतां सोमश्च जुष्टरिक्तसामच बृहच्चरतन्तरं च सदेव अगन्मावेता अभूम प्रजापतेः प्रजा अभूम भेट् स्वाहा हरिः ॐ मादिजं वाजं रपते मनोजजुहुरपते साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजासौजो मयि प्राणापानौ जन्मे चिकरं चक्षुः हृदयस्य मनसो वातिकरेणं बृहस्पतिं मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः प्रयानश्चित आभुवदूति सदा बृहः सखा प्रया शतिष्ठया भृता तस्मा सद्यो मदानामकु इष्टो मत्सनन्दसः दृढा चिदारुजे वसु अभि पुनः सखीनाम विदाचरिकरेणाम् शतम् भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे पृथन्न कया स्तोतिभ्य आपर इन्द्रो विश्वस्य राजति शन्नो अस्तु विपदे शञ्चतुपदे शन्नो मित्रः शम्बरुणः शन्नो भवद्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो गातः भवदाग्मो शन्नस्तवतु सूर्यः शन्नः कनिप्रदेवः जन्यो अभिवलिखतु अहानि सम्भवन्तु नः शुरात्रिः प्रतिदीयताम् शन्न इन्द्रामे भवतामवोभिः शन्न इन्द्रा वरुणाराधव्य शन्न इन्द्रा पूगणापाय साधौ शमिन्द्रा सोमा सुविताय शञ्जोः शन्नो देवीरभिष्टाय आवो भवन्तु पीतले शञ्जोरभिश्रवन्तु नः स्यो न पृथिविनो भवान् वृक्षरानिवेशनि यच्छानः शम्म सप्रथा ोस्तान ऊर्जे दधाधन महेदनाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हरः कुशदेनिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आगोजन यथा जनः द्यौः शान्तिरन्तरिक्षकौ शान्तिः पृथिवी शान्तिरामः शान्तिरोखदयः
शांति गणसपत शांति विश्व देवा शांतिर्ब्रह्म शांति सर्वो शांति शांतिरव शांति शांतिर्मोहुका सर्वाणी भूता समीक्षंतम मित्रस्याहं चक्षुका सर्वाणी भूता समीक्षे मित्रस्या चक्षुका समीक्षामहे ऋते दृग्मुहमा ज्योक्ते सन्दृशि जीव्यासं ज्योक्ते सन्दृशि जीव्यासं नमस्ते हरसे शोचिके नमस्ते अस्वजिके अन्यास्ते अस्मत् बन्धुहेतयः भावगो अस्मभ्यग्मु शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इन्द्रवे नमस्ते भगवन्नस्तु यतः स्मः समीहसे यतो यतः समीहसे ततो नो अभयं गुरु शन्नः गुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आपूपदयः सन्तु दुन्मित्रिया तस्मै सन्तु ज्योस्मान्वेष्टियन् च भयं विघ्मः तच्चक्षुरदेवहितं गुरस्ताच्चुरमुच्चरत पश्येम शरदः शतं जीविर्म शरदः शतं शृणुयाम शरदः शतं प्रभ्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शरदो